नमो नमः कवयः क्रन्ददर्शिनः। ये कवितां लिखन्ति ते क्रान्तमेव पश्यन्ति, क्रान्तमेव विचारयन्ति, ते महन्तः सन्ति। प्रत्येकस्मिन् दिने यः विचारः भवति सः विचारः उत्कृष्टः भवति, यदि तस्मिन् विचारे कान्ता कामना वर्तते। वयं प्रतिदिनं व्यवहारं कुर्मः मित्रैः सह, परिजनैः सह, बन्धुभिः सह, अयं व्यवहारः स्वाभाविकः। अस्माकं व्यवहारे परिवर्तनं भवति जनानां वयसानुसारम्, एतत् सत्यम्। किन्तु व्यवहारे यदि विनम्रता भवति तदा अयं व्यवहारः अस्मभ्यं ज्ञानं प्रयच्छति, अयं व्यवहारः अस्मभ्यं धैर्यं प्रयच्छति। अतः अस्माकं व्यवहारः उत्तमः स्यात्। यदि व्यवहारः उत्तमः अस्ति तदा आत्मसन्तोषः प्राप्यते। यदि आत्मसन्तोषः व्यवहारे प्राप्यते तदा सर्वं कल्याणमयं भवति। अतः अस्माभिः व्यवहारः उत्तमः करणीयः। गद्यस्य प्रयोगः व्यवहारे भवति। यदा वयं विभिन्नैः जनैः सह वार्तालापः क्रियते तदा अस्माकं व्यवहारः तान् प्रति, ताः प्रति च उत्तमः स्यात्। यदि उत्तमः व्यवहारः भवति तदा वयं सन्तोषम् अनुभवामः, तदा श्रोतारः अपि सन्तोषम् अनुभविष्यन्ति। अतः अस्माकं व्यवहारः सर्वेषां कृते उत्तमः भवेत्, साधु भवेत्। व्यवहारः दर्पणः भवति। मनुष्यः यथा व्यवहारं करोति तथा व्यवहारं प्राप्नोति। गद्यम् एव अस्माकं व्यवहारे मुख्यां भूमिकां निभालयति। यदि अस्माकं व्यवहारः सुखयुक्तः भवेत्, समृद्धः भवेत्, लोकानुसारं भवेत्, तदा तेन एव व्यवहारे सर्वे सन्तुष्टाः भविष्यन्ति। व्यवहारे गद्यस्य आवश्यकता वर्तते। अतः यदा व्यवहारः क्रियते तदा गद्यस्य प्रयोगः अस्माभिः अनेकं क्रियते, बहु क्रियते। अतः अस्माकं व्यवहारः शान्तः भवेत्, शिष्टः भवेत्, लोकप्रियः भवेत्, कदापि अकल्याणकारी न भवेत्। यदा कश्चित् दुःखी भवति तदा अस्माकं व्यवहारः अपि तदनुसारम् उत्तमः भवेत्, येन तस्य व्यवहारे परिवर्तनं भवेत्, एवम् अस्माकं मनसि भवेत्। सर्वं मनसि निधाय एव अस्माभिः व्यवहारः कर्तव्यः। उत्तमः व्यवहारः एव मर्यादा वर्तते। अस्माकं व्यवहारे मर्यादा स्यात्, मर्यादा एव स्यात्। यदा मर्यादा न भवति तदा व्यवहारः अनुत्तमः भवति, तदा श्रोतारः दुःखी भवन्ति। गद्यं कवीनां, क्रान्तदर्शिनां, साधारणजनानां, विशेषजनानां
आदर्श स्वरूपम भवति। अतः अस्माकं व्यवहारे गद्यं स्यात्, सुखकरं स्यात्, लोकानाम् अनुसारं स्यात्, व्यवहारस्य योग्यं एव स्यात्, तदा सर्वे प्रसन्ना भविष्यन्ति। एवं कथयित्वा अहं विरामि। नमो नमः।